श्री भावी समीरा श्रीवादराज गुरु सार्वभौम विरचित श्रीमद्भागवतानुक्रमणिका हरि ओम। जन्माद्यस्य एतोन्मयातितरतश्च अर्थेषु विज्ञस्वराट् तेने ब्रह्म हृदय आदिकवये मुह्यन्तियं सूरयः यथा विनमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तर्वोऽपि नेदिस्तुं सर्वभूतहृदयं मुनिमानतोऽस्मि। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतद्रव्यसंवितं पिबत भागवतं रसं आलयं मुहुरहो रसिका भुवि भावुकाः। धर्मप्रोच्छितकैतवोत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु विशदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुद्यतेऽत्र कृतिभिः शुश्रूषभिस्तत्क्षणात्। रमाय रमणं नत्वा तुरङ्गवदनं हरिम् अनुक्रमणिकाध्यायं व्याकरिष्येथा मति। मङ्गलाचरणं प्रोक्तम् अधिकार्यादिवर्णनं सूतशोणकसंवादः शूद्रजन्मा प्रकीर्तनं श्रीमद्भागवतश्चैव कथनं च प्रकीर्तनं पाण्डवानां कथा प्रोक्ता सेनायुद्धं परस्परं गदायुद्धेन भीमेन दुर्योधनवधस्तता अश्वत्थाम्नास्तु पार्थेन युद्धं तेन पराजयः शिरोमणेस्समाधानं कृष्णे नैवेतुमोचनं पाण्डवागमनं भीष्मस्तुतिरत्रैव कीर्तिता देहत्यागस्तु भीष्मस्य धर्मराजस्य पालनं कृष्णस्य संस्तुति कुन्त्या कृता भक्त्यात्रा कीर्तिता। द्वारकागमनं पश्चात् उत्तरागर्भपालनं देहत्यागस्तु संप्रोक्तो गान्धारी धृतराष्ट्रयोः प्रलापाश्चैव पार्थानां यदुनाशास्ततः परं स्वर्गप्राप्तिः पाण्डवानां राज्यप्राप्तिः परीक्षितः तदुत्पत्तिसमाख्यानं दिग्जये कलिनिग्रहः मृगाय गमनं प्रोक्तं विप्रशापात्ततः परं भागीरथ्यां प्रवेशश्च शुकस्यागमनं ततः विंशतिस्तत्र चाध्यायः आद्ये स्कन्दे प्रकीर्तिताः इति प्रथमस्कन्दः।